श्री राम जय जय राम। श्री जानकी स्तुति। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसन्त्रे भक्ताभीष्टां सरस्वतीं। पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम्। अनुग्रहपरां वृद्धिम् अनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहम्। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि। चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि। धर्मनिलयां करुणां वेदमातरं। पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि। चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धिशिवां शिवकरीं सतीं नमामि। विश्वजननीं रामचन्द्रेष्टवल्लभां। सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा। इति श्रीस्कान्दमहापुराणे सेतुमाहात्म्ये श्रीहनुमत्कृता श्रीजानकीस्तुतिः सम्पूर्णम्।